पुष्पग्नं ग्रामत् शासनानसने अभि तस्मात् विराड जायता विराजो अधिपूरुषः च जातो अच्छरिच्यता पश्चात् भूमिमधोपुरः यत्पुरुषेण हविषाः देवायज्ञमतन्वत तं यज्ञं बर्हिषे प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अहिजयन्तः साध्यार्ष्यश्च ये तस्मात् सर्वहुतः संव्रतं वृषदाद्यं पशुगस्नागश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् सर्वहुतः रजस्सामान् जिग्निरे चन्दागं च जिग्निरे तस्मात् यजस्तस्मादजायत तस्मादस्माजायन्त एकेशो भयाततः गावोह जिग्निरे तस्मात् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु वारे सर्वान् रूपान् विचित्य धीरः नामान् कृत्वा वदन यदास्ते दादापरस्ताद्यमुदाजहार नान्यबन्धायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः ह्रेश्वरे लक्ष्मीश्च पत्न्योः अहोरात्रे वास्वे नक्षत्राणि रूपम् अस्मिनो व्यार्तम् इष्टं मणिषाणाम् अमं मणिषाणां सर्वं मणिषाणाम् शुद्धिभासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहं पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यत्करणीं विष्णुं सुवर्णां हेममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं तन्नो लक्ष्मी प्रचोदयात् धराय विद्महे सर्वसिद्ध्यै धीमहि तन्नो धरा प्रचोदयात् विष्णुचित्तात्मजाय विद्महे श्रीरङ्गपद्मै धीमहि तन्नो गोदा प्रचोदयात् ॐ दच्चं योरावृणीमहे गातुं यज्ञपतये दैवेः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगात भेषजं शं नो अस्तु द्विपदेः शं चतुष्पदे ॐ शान्तिः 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 हरिः ॐ।